आश्चर्यो गवां दोहो अशिक्षितेन गोपालकेन इत्यादौ तद्विषयत्वात्। तस्य उभयप्राप्तो कर्मणि इति सूत्रेण कर्मणि इति शब्दम् उच्चार्य या षष्ठी नियमिता तत्र गोपालक इत्यादौ तद्विषयत्वात् अत एव समस्तम् एव पदम्। अनेन एतं सेतुं तीर्त्वा इत्यस्य अथ दहराकाशं प्राप्तस्य सूत्रत एव उभयत्रापि षष्ठीयुक्तत्वात् दहराकाशं प्राप्तस्य इति अनेन तं सेतुं तीर्त्वा इत्यस्य अथ य आत्मा स सेतुर्विधृतिः सेतुवद असङ्करापादकत्वेन तेन प्रागवर्णितमेतत् दहराकाशं प्राप्तस्य इत्यर्थः इति दर्शितम्। अंधत्वादेः इत्यादि शब्देन श्रुतौ विदघोषतापि शब्दाभ्यां मुक्त्या आयुधाधिवेधव्याधि तत्र आयुधादिवेधव्याधि इति मुक्तदशायाम् आयुधादि विद्धः सन्न विद्धः अर्थात् शस्त्रादिभिः विद्धो भी स तु न विद्यते तस्य वेदः न भवति। यदा आकाशः मुष्टिघातादिभिः आकाशः प्रहर्तुं न शक्यते आकाशः एवमेव स्थूलाकाशेऽपि मुष्टिघातेन तस्य प्रहारः न शक्यते चिदंबरे चिदाकाशे तु का कथा। एवमेव श्रुतौ विद्धोपतापि विद्ध उपतापि विद्धः अंधः अनंधः विद्धः अविद्धः और मुक्तः न किम आयुधादि वेदव्याधि संगृहीत। तो वेदः मुक्त तत्र विद्ध अविद्धः इत्यादि शब्देभ्यः अंधः अनंधः इत्यादि शब्देभ्यः शस्त्रादि वेदव्याधि संगृहीतौ सततोदित प्रकाशत्व अपहत पापमत्वा शब्दाभ्यां सप्तम्यंत प्रथमान्ताभ्याम् अपि न तमहरेद न तम अहरेव अभिनिष्पद्यते सकृति विभातो येष ब्रह्मलोक इति सकृति इति वाक्यो अर्थो वाक्ययोरर्थः गृहीतः एवं दहराकाशस्य परमेश्वरत्वम् उपपादितम्। यक्षानुरूपा बलिर्दीयते यथा यक्षः यथा पूर्वपक्षेण यथा आक्षिप्यते तत्समाधानाय अत्र तदनुकूलं दीयते अन्यथा तु न कस्यापि प्रतिपत्तिः। दहराकाश एव दहराकाशे तस्मिन् सर्वं प्रतिष्ठितम् इति युक्ते भूतसमुदायः अपि दहराकाशे प्रतिष्ठितं भवति। तस्य पृथक् तेषु एव किं परमेश्वर बुद्धिः यद्वा तस्यैव अस्मिन् सूत्रे तस्य हेतोः अनुकृतेः तस्य अनुकृतेः तस्य च इत्यत्र जीवस्य प्रसङ्गः नास्ति इत्येव अत्र राद्धान्तितम्। पुनरपि प्रमाणान्तरम् आह अपि च स्मर्यते ये स्थूणानि खननन्यायेन श्रुतिस्मृति इत्यादिभिः तो अत्र एतावता श्रौतम् उपनिषदां प्रमाणानि प्रस्तुतानि इदानीम् अपि च स्मर्यते इति वचनात् दहर पुण्डरीकान्तर्वर्तित्वम् उपास्यत्वं च ब्रह्मणः स्मर्यते। दहर पुण्डरीकान्तर्वर्तित्वम् उपास्यत्वं च ब्रह्मणः स्मर्यते। पुरा प्रोक्तं वेभ्यो उपास तत्र यदेनम् अनधीत्य केवलं वैष्णवग्रन्थाः परिशील्यन्ते केवलं तत्र ये भवन्ति अपरे वा शैवपरा वा ग्रन्थाः परिशील्यन्ते तर्हि कदानीमपि विवादः न प्रशमिष्यति। उपास्य उपासनयोः तत्र साध्य साधकयोः अभेदव्यपेक्षया दहरान्तर्वर्तित्वम् उपास्यत्वं च ब्रह्मणः स्मर्यते। दहरान्तर्वर्तित्वम् उपास्यत्वं तदन्वेष्टव्यं तद्विजिज्ञासितव्यम्। अन्वेष्टव्यम् इत्यनेन तस्य
तस्य तत् दहरान्तरवर्तित्वम् उपास्यत्वम् अन्वेष्टव्यम् उपासितव्यम् जिज्ञासितव्यम् स्वात्मा भेदेन अभ्युपगन्तव्यम् गुरूपदेशात् विज्ञेयम् पुरुषं कृष्णपिङ्गलम् तत्र गुरूपदेशात् पुरुषं कृष्णपिङ्गलम् इति स्व उमया उमा शबलितः चित्शक्ति शबलितः परमेश्वरः एव दहराकाशे विराजमानः तस्यैव अत्र गुरूपदेशादेव तद्विज्ञेयम् अत्र यतो हि शास्त्रार्थे वाक्यार्थे बहुविधाः तत्र नाना मतान् किं ऋजु कुटिल नाना पथजुषां ते सर्वेपि स्वमतम् अनुसृत्य वेदार्थम् अन्यथा अन्यथा कल्पयन्ति तो तेन कदाचित् व्यामोहः मा भूत् इति कृत्वा गुरोर्वाक्यम् एव आगमशास्त्रे सर्वोपरि स्वीक्रियते कथं भगवन् गुरोर्वाक्यम् एव गुरुणा परम्परातः शास्त्रार्थं महातात्पर्यं निश्चित्य तं महातात्पर्यं पुरस्कृत्य एव एकैकस्य वाक्यस्य अर्थविचारः भवति ये प्रतिवाक्ये संपूर्णं शास्त्रं पर्यालोच्य तदनन्तरं गुरुपरम्परातः ये गुरूपदेशात् विज्ञेयं पुरुषं कृष्णपिङ्गलम् अथवा परमात्मानं परमानंद विग्रहं ये मन्ये स्मृतिवाक्यम् एतत् क्वचित् पुराणादिषु एवं लिखितम् अथवा वैकल्पिकेन यद्यपि तु गुरुः भवति वेदांगः अधीतवेदः शिष्यश्च भवति अधीतवेदः यदि अनधीतवेदः अक्षरग्रहण पदार्थग्रहणाभावात् तात्पर्य ग्रहणेपि तस्य सामर्थ्यं न भवति अत एव तत्र भवति शास्त्र निश्चयदार्ढ्यं शास्त्र तात्पर्य निश्चयदार्ढ्यम् अपि तत्र उपजीव्यते तत्र आयाति स्मार्तम् उपदेशसाहस्र्यां भगवता भाष्यकारेण उक्तं स्मृत्यादिभिः लब्ध परमात्मलक्षणः वा वैकल्पिकेन श्रोत्रियः नास्ति अर्थात स्ववेदशाखायाम् अकृतभूरि परिश्रमाः केचन अतीव निर्विण्णाः वैराग्यम् आसाद्य वेदाध्ययनात् पूर्वमेव प्रव्रजिताः तेषां ते अतीव बहुकृताः भगवता भाष्यकारे तो तेषां जन्मान्तरीय वेदाध्ययनेन ते उपकृताः इदानीं वेद महातात्पर्यम् अंजसैव अर्थात बिना अनायासम् एव अधिगच्छन्ति तो अन्येषां कृते तेभ्यः उपकृताः गुरूपदेशात् विज्ञेयं परमानंद विग्रहं कृष्णपिङ्गलं पुरुषं परमात्मानं परमानंद विग्रहं गुरूपदेशात् विज्ञेयम् ब्रह्मपुरे गार्गी दहराब्ज खमध्यमे मध्यमे अभ्यासात् संप्रपश्यन्ति सन्तः त्वं च तथा कुरु तो तादृशाः किं भवति गुरूपदेशात् कृष्णपिङ्गलं परमानंद विग्रहं परमात्मानं ये ब्रह्मपुरे ब्रह्मपुरे नाम हृदयाकाशे हृदयपुण्डरीके हे गार्गी दहराब्ज मध्य में दहराकाश मध्ये अभ्यासात् संप्रपश्यन्ति अत्र अभ्यासः ब्रह्माभ्यासं विदुर्बुधाः ब्रह्माभ्यासः भवति अन्योन्यत् कथनम् अन्योन्यत् प्रबोधनम् ब्रह्माभ्यासेन तर्हि एव अभ्यासात् संप्रपश्यन्ति इति बहुवचन निर्देशः अभ्यास विषये यद्वा विजातीय तिरस्कार सजातीय प्रवाह रूप विचारेण तम संप्रपश्यन्ति सन्तः त्वं च तथा कुरु स्वहृदय कमल मध्ये दीपवद्वेदसारं प्रत्यगात्मानं उपास्व तत्र गार्गी इत्यादीनां वेदाध्ययन वैकल्येन वेदाध्ययनादि अभावे तन्न भवितुमर्हति इति न वक्तव्यम् गुरूपदेशात् पुरुषं कृष्णपिङ्गलम् अर्थात् स्मृत्यादिभ्यः लब्धपरमात्मलक्षणाः अपि स्वहृदये परमेश्वरं ध्यातुम् उपासितुं शक्नुवन्ति इत्यादि ततः परज्योतिस्वरूपं मुक्तप्राप्यं परशक्यमा उमा
सनाथम परशक्ति उमा सनाथम परम ब्रह्म दहरपुंडरीकाकाशपद्यवरती स्वाभाविक अभदपात्मत्वादि गुणकम उपासनीयम इति सिद्धम। तो परशक्ति उमा सनाथम, यस्मिन् ये परशक्ति उमा सनाथम परम ब्रह्म, उमा सनाथम परम ब्रह्म अर्थात शिवम, तस्यैकस्य शिवस्य ये सत्यज्ञानमये किं वर्तते, महता गूढ़ार्थ दीपिका परिशीलिता रामचंद्र शर्मा परब्रह्मण्युमाश्लेषतः यत्र ऐश्वर्यवती ईश्वरेति विधयैकान्तिक्युपेता स्थिति। एवं आचार्य। तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षयक्षमतमां मूर्तित्रयीं ताम्नम्। परब्रह्म ततः स अर्धविकलमिवाभौ ततो उपनिषत् प्रक्रियापि वर्तते। शिवयोः स्वरूपेण परब्रह्म आविर्भवति, तदनन्तरं ब्रह्मणि उमायाः उमा अर्थात स्व प्रकृतिम् अवलंब्य वशीकृत्य तस्मिन् शोभम् उत्पाद्य त्रिगुणादिसंयोगेन जगज्जन्मादि हेतुत्वं भवति परमेश्वरस्य। तो एवं दहराकाशस्य परमेश्वरत्वम् उपपादितम्। अभ्यासात् संप्रपश्यन्ति सन्तस्त्वं च तथा इत्यादि। ततः परम ज्योतिस्वरूपं मुक्तप्राप्यं परशक्तिमासनाथं परम ब्रह्म हृदपुंडरीकाश आकाशमध्यवर्ती स्वाभाविक अपदपापत्वादि गुणकम् उपासनीयम् इति सिद्धम् इति दहराधिकरणम्। अंतिमे सूत्रे प्रमाणान्तरम् अपि च स्मर्यते, अर्थात स्मृतिः अपि स्मार्तम् अपि प्रमाणं योगयाज्ञवल्क्यश्रुतिः यत्र उदाहृता। दहराकाशस्य परमेश्वरत्वम् उपपादितं, तदन्तरवर्तिनोऽपि परमेश्वरत्वम् उपबृंहणेन व्यक्तीकर्तुं सूत्रम्, अर्थात तदन्तरवर्तित्वेन अपि च स्मर्यते योगयाज्ञवल्क्यश्रुतौ ध्यानाध्याये कैश्चित् प्रकारे। योगयाज्ञवल्क्य मन्ये योगयाज्ञवल्क्य इति कस्य रामायणे वाल्मीकि रामायणस्य कश्चित् पर्यायः भविष्यति। योगयाज्ञवल्क्य श्रुतिः काचित् श्रुतिः वर्तते यद्वा योगयाज्ञवल्क्यः चतुर्थ वशिष्ठरामायणं। योगयाज्ञवल्क्य श्रुतौ ध्यानाध्याये कैश्चित् प्रकारैः एवं परमेश्वरः ध्यातव्यः इति ध्यानम् उपदिशति गार्ग्यै याज्ञवल्क्य। परमात्मानम् इति तस्या शिखाया मध्ये परमात्मा व्यवस्थितः इति मन्त्रयोः उपसंहारः। परमात्मा विग्रहम् इति यच्च अस्य इह अस्ति इति वाक्यार्थश्च। यच्च अस्य इह अस्ति, इह अस्मिन् स्थूलाकाशे यत्किं विद्यते तत्सर्वं हृदयाकाशे अपि विद्यते। अस्यापि परमानन्द विग्रहं गुरूपदेशाद् विज्ञेयं तं चेद् ब्रूयुः आचार्य निबन्धन ज्ञापितस्य गुरूपदेशावश्यकत्वात्। अर्थशास्त्र पुस्तकादि निरीक्षणेन कस्यचित् अवरेण न नरेण अवरेण प्रोक्तं सुविज्ञेयं मात्थ अणुरेष धर्मः। यः कश्चिदपि बालिकः नापि तद्विहिति वार्तां यस्य कस्यापि सकाशात् श्रुत्वा गुरुर्न भवति। आगमोक्त अन्यत्र तु गुरुः भवति श्रोत्रिय ब्रह्मनिष्ठः श्रोत्रियो वृजिनो कामातः। वैदिकेषु गुरवः भवन्ति श्रोत्रिया अव्रजिनाः पापस्पर्श मुक्ताः अकामहताः, ते भवन्ति गुरवः श्रोत्रियो वृजिनो कामः। आगमशास्त्रे गुरवः भवन्ति शक्तिपात दीक्षा समर्थः और मलादिक्षपणे अलम योग्याः और अधीत संपूर्ण निगमागम शास्त्रे तत्र सुमुखः सुव्रतः स्वच्छः सुमुखः सुंदरः स्वच्छः इत्यादि आगमोक्त गुरु आगमोक्त गुणोपेतः गुरुर्भवति आगम शास्त्रे पाशुपत शास्त्रे वा, और स तु साक्षात् शिव एव मन्यते।
तादृशात् गुरोः सकाशात् गुरूपदेशावश्यकत्वस्य पुरुषं कृष्णपिङ्गलम् इति ऋतं सत्यम् इति मन्त्रार्थस्य पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। तो अस्य अर्थः ऋतं सत्यं परं तत्र कृष्णपिङ्गलं प्रकृतिपुरुषयोः संघट्ट विवेक्षया एवं भवति। ब्रह्म ब्रह्मपुर इति अथ यदिदमस्मिन् ब्रह्मपुर इति उपक्रमार्थं धराब्ज खमध्यग खमध्यम हृदयाकाशस्य अंतर्वर्ती अंतरे भवति ब्रह्मपुरं ब्रह्मलोकम् तस्मिन् यद अन्तस्थिति उक्तार्थस्य अभ्यासात् संप्रपश्यन्ति इति अन्वेष्टव्यं विजिज्ञासितव्यम् इत्यस्य स्वाभाविकी यद्यपि अपहत पाप्मत्वादिकं धराकाशत्वेन प्रागुक्तं तथापि तदभिहितदृष्ट्या तन्मध्यवर्तिनी अपि तत् कीर्तनम् उपपद्यते। तत्र अपहत पाप्मत्वादीनां ब्रह्मलिंगानां स्पष्टानाम् अपि पूर्वपक्षे धराकाशात् अन्यत्र तदंतरवर्ती वर्धिनी एव अन्वयात् स्पष्ट ब्रह्मलिंगता। यद्यपि अपहत पापमत्वात् ब्रह्मलिंगानां स्पष्टत्वं वर्तते शुद्धमपापविद्धं कविर्मनीषी परिभू स्वयं भूयाथा तत्त्वतो वरदान व्यतधा शाश्वतीभ्यः समाभ्यः अतीव स्पष्टं ब्रह्मलिंगं लिंगः अत्र वर्तते। किन्तु अत्र अपहत पापमत्वादीनां स्पष्टानां ब्रह्मलिंगानां स्वमतं साधयितुं जनैः अन्यथा अर्थः क्रियते तेन आयाति अस्पष्ट ब्रह्मलिंगता। तो क्वचित् केचित्सु अंशेषु स्पष्टत्वं केचित्सु अंशेषु वादिना पूर्वपक्षेण पूर्वपक्षस्य आक्षेपेण भवति अस्पष्टलिंगत्वम्। एवमेव अत्र स्पष्ट ब्रह्मलिंगतायाः विचारः जातः। पूर्वपक्षे धराकाशात् अन्यत्र तदन्तर्वर्तित्वं तत्र स्थानी विपदेशात् च इत्यादि सूत्रेभ्यः पूर्ववर्ती धराधिकरणात् अपि पूर्ववर्तीभ्यः सूत्रेभ्यः तत् असकृत् बहुधा मीमांसितम्। अथ दहराधिकरणं नयमणिमालायां तो दहराधिकरणम् इत्यादीनां मतान्तरेषु अर्थात् अन्य संप्रदायेषु कीदृशो अर्थः कृतं दहराधिकरण अन्तर्वर्तीनां सूत्राणां तत् श्वः विचारयिष्यामः। इदानीं किञ्चित् चिदगगनचन्द्रिका अवलोक्यते। कः श्लोकः आसीत् भोवी भट्टजी? जी दृश्यामि स्वामीजी। देखो, ग्राह्य ग्राहक संवित्तिः सामान्या सर्वदेहिनां योगिनां तु विशेषोऽत्र विषये सावधान। साधारण अहं चैत्रः मैत्रः ग्राहकः मया घटादीनि अवलोक्यन्ते तो अहं ग्राहकः घटादीनि ग्राह्यानि और ग्रहणं चक्षुरादि द्वारा अंतःकरण संभिन्ना वृत्तिः चक्षुरादि द्वारा बहिर्निर्गत्य घटस्य आवरण अज्ञानाकारम् आवरणं भक्त्वा तेन ऐक्यं प्राप्ताः अयं घटः इति प्रमाजन्यते। तत्तु सामान्यं। किन्तु योगिनाम् अत्र सावधानता भवति। योगिना ग्राह्य ग्राहक ग्रहण इति भेदम् एकमुष्टम् एव तत् त्रिसृषु एव ग्राह्यत्व बुद्धिः कृते सति योगिनः किम् आत्मनः प्रत्यवमर्शात्मकत्वं स्वप्रकाशात्मना शिवेन ऐक्यं प्राप्तः संपूर्णं ग्राह्य ग्राहक ग्रहण इति त्रिपुटी संपूर्णं मेयकोटौ न्यस्य तृतीयेभ्यः अतीताः स्वात्मानं भावय। भगवत्या मरीचया कर्तृभूता क्रमेण मेयमान मेत्ररूपां त्रिपुटीम् आत्मसात् कुर्वत्यः काल्याः शुश्रूषां कुर्वाणा दृश्यन्ते। तो या रश्मयः विमर्शरश्मयः भगवतीं यद्यपि विमर्शरश्मयः प्रत्यवमर्षात्मिकाया भगवत्याः पृथग्भूताः न सन्ति। तो ताभिः नुचरिताः ताभिः परिवारिताः स्वदेहो भूताभिर्घृणविरनिमाद्याभिरमराः निषेवे नित्ये त्वामहमिति सदा भावयति।
तो ग्राह्यमत्र पुरतो हरन्ति ते, कस्य विचारः जातः जातः न वा? जाता स्वामीचरण। एकवारं पुनः पठ्यते। ग्राह्यमत्र पुरतो हरन्ति ते, ग्राह्यमत्र पुरतो हरन्ति ते, यत्पृथग्ग्रहणमप्यसुं ततः यत्पृथक् ग्रहणमप्यसुं ततः ग्राहकांश्च वरदे मरीचयः ग्राहकांश्च वरदे मरीचयः तास्त्वदर्पितजगद्विजृम्भणाः। तास्त्वदर्पितजगद्विजृम्भणाः। तव जगद्विजृम्भणाः, त्वदर्पितजगद्विजृम्भणाः मरीचयः ग्राह्यं हरन्ति, ग्रहणं हरन्ति, ग्राहकं च हरन्ति। तो हे वरदे प्रपन्नार्ति हरणपूर्वकं मनोभीष्टवरदानोक्तेः, देवी प्रपन्नार्ति हरे प्रसीद। किं वर्तते श्लोकः किमस्ति? देवी प्रसीद मातः जगतोऽखिलस्य, प्रसीद विश्वेश्वर पाहि विश्वं त्वमीश्वरी देवी ईश्वरी चराचरम्। देवी चराचरस्य। तत्र वरदे इति, तत्र वरदेन वरं ब्रूहि तया अस्माकं परं दत्तं किम् आसीत्? भवतां नाशयिष्यामि तत्क्षणात् परमापदा इत्यादि इत्यादीनि ये वरः केवलं येषामेव भवति, देवतानां देवेभ्यः याच्यते, देवेभ्यः एव दिव्या वा दीयते। वरदे तत्र वरः भवति शक्तिपातादिभिः परमेश्वरस्य स्वभाववितरणं भवति वरः, तं प्रयच्छति। हे वरदे, तु वरः सर्वाधिकं, वरः श्रेष्ठेपि वर्तते। श्रेष्ठे अर्थे वर इति शब्दः क्वचित् अस्मिन् भास्कररायेन लिखितं। वरः नाम वरं भवति श्रेष्ठं, तत्र श्रेष्ठे अर्थे वर्तते। तो सर्वश्रेष्ठं किं दातुं शक्यते भगवत्या? मनोभीष्टवरदानोद्यते ते तव मरीचयः। मरीचयः ये निर्विण्णः, मुमुक्षुः न वर्तते, यः मुमुक्षुः नास्ति तस्मै बहिर्मुखतया तं बहिर्मुखतया प्रपञ्चाय समर्पय। प्रतिबध्नात्यभीकान् मरीचयः विमर्शरश्मयः साधकं बहिर्मुखतया प्रतीक्षन्ते। त्वदर्पित त्वयि अर्पित स्वरूपत्वेन स्थापितं धृतं यज्जगत् ते विजृम्भणा स्फुरत्ता यासां ताः तच्छीलाः। मरीचयः, मरीचीनाम् अर्थात मरीचयः रश्मयः, रश्मीनां तु स्वरसतोऽपि बहिर्मुखतया प्रसरणम् एव शीलम्। प्रसरन्ति रश्मिरूपेण, तेषां प्रसारः एव ताच्छील्यम्। बहिः प्रपञ्चरूपेण, शाब्दीसृष्टिरूपेण, आर्थिसृष्टिरूपेण प्रसरति, स्फुरन्ति इत्येव तत्र ताच्छील्यम्। अव्यवहित पूर्वपद्ये विश्वभक्षणरसिका इति स्वभावतया वर्णिता। तत्र दृश्यप्रपञे पुरतः समक्षस्थितं ग्राह्यं मेयं पूर्वं हरन्ति। तत्र क्रमः किं वर्तते? एक तत्र प्रमितिप्रमाण प्रमेययोः युगपद्देव अलङ्ग्रासस्यापि तत्र यद्यपि भगवती स्वतन्त्रा, क्रमः अक्रमः क्रमाक्रमः इति पक्षे भगवती स्वयं स्वतन्त्रशक्तिभूता, स्वयं कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्था, किन्तु साधारणतया लौकिकदृष्ट्या यया रीत्या प्रसरः विजृम्भणं भवति, तस्य प्रतिप्रसवः, तस्य प्रति तत्र संवरः अपि तया एव रीत्या, संहारः अपि तया एव रीत्या भवितुमर्हति। तो दृश्य प्रपंचे समाक्षिप्तं ग्राह्यम् एवं पूर्वं हरन्ति। प्रविलापनम्। इन्द्रियेभ्यः परा हि अर्था, अर्थेभ्यश्च परं मनः, मनसस्तु परा बुद्धिः। अर्थाः इन्द्रियाणि, अर्थाश्च भवन्ति मेयकूटौ। मेयात् प्रमेयात् पृथक् स्थितं ग्रहणम् अपि ज्ञानमपि। अमुं बुद्धिस्थितं हरन्ति, हरन्ति तत्र सूक्ष्मतरे व्यापकतरे प्रविलापयन्ति, आहरन्ति। ततो ग्राहकान् प्रमात्रीन् अपि चोप्यर्थे हरन्ति। तदनन्तरं ग्राह्यं
ग्राह्यम स्वस्मिन् प्रविलापयति और ग्राहकम स्वस्मिन् प्रविलापयति। और तदनन्तरं ज्ञानस्य आनन्त्यात् ज्ञेयम् अल्पम्। ज्ञाने यदानीं ज्ञेयम् अल्पं भवति ज्ञानस्य आनन्त्यात् ज्ञेयम् अल्पम्। अर्थात् यदानीं ज्ञानी ज्ञप्तिमात्रत्वे ज्ञानं यदानीं ज्ञेयं स्वल्पं भवति तदानीं ज्ञानम् अनन्तं भवति। ज्ञानस्य आनन्त्यम् अनन्तम् एव ज्ञानम्। ज्ञाने यदि रहितं ज्ञानं भवति ज्ञप्तिमात्रम्, तत्र ज्ञानम् एव सम्प्रवृद्धं सज्ञेयम् अल्पयति। एतेन तयोः पार्थक्यं सुस्थम्येव। कस्य ग्राह्यग्राहकयोः। अत्र पद्ये त्रिपुट्या लयक्रमोऽपि संहारक्रमवर्णनव्याजेन सङ्केतितः। मेयं मितौ मितिश्च प्रमातरी इति एवं संहारक्रमः। मानस्य लयोऽन्तरभावो न कुत्रापि भवति। भवानेकः शिष्यते भागवते वर्तते, भवानेकः शिष्यते शेषसंज्ञः। अत्रापि परप्रमात्री विमर्शात्मा काली शक्तिरेव शेषसंज्ञिका पर्यन्ते स्थायिनी इति स्तुतिर्व्यज्यते। क्वचित् सम्प्रदायः अपि वर्तते। कालकर्षिणी भगवती एव वैष्णवेषु अनन्तरूपेण आराध्यते। सा एव कालसङ्कर्षिणी। यथा इदानीं भविष्यति भगवान् स्वपिति मासद्वयं प्रावृषे भगवतः चातुर्मासे भगवान् स्वपिति। तो प्रसुप्ते भगवती कालस्य प्रवर्धनं कालसङ्कर्षिणी नामधेयया शक्त्या क्रियते। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। गीतोक्त्या क्रियया ज्ञाने लयः। ज्ञानस्य बहिर्मुखेच्छया इच्छायां लयः। इच्छा च काली शक्तिरेव विमर्शाख्या। इदानीं श्मशानेश्वरम्। अत यस्यापि विचारः अस्माभिः कृतं एकवारं पठ्यताम्। यः श्मशान इह भूतघस्मरे, यः शमशान इह भूतघस्मरे, रजयतेऽम्बकरवीरनामनि, रज्यतेऽम्बकरवीरनामनि, ग्राहकं ग्रससितं श्रुतं महा, ग्राहकं ग्रसितं श्रुतं महा, कालमप्यसुहुताशदुर्ग्रहः, कालमप्यसुताशदुरग्रहः, ग्राहकम् अपि ग्रससि। महाकालं ग्राहकः भवति अपरप्रमाता। महाकाल एव ग्राहकः। तो भूतघस्मरे पंचमहाभूतानां यत्र लयः भवति, रज्यते अम्ब करवीरनामनि। करविहे अम्ब करवीरनामनि महाकालः रज्यते। तत्र मोदति। श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचरा चिताभस्मालेपस्रगपिनिकरोटी परिकरम्। तो ग्राहकम् अपि यः ग्रसति। ग्राहकं कालम् अपि महाकालमलं ग्रसन्ति लिखितं। महाकालः कालं ग्रसति। कालस्य ग्रसनात् महाकालः। महाकालम् अपि या ग्रसति। कालं महाकालमलं ग्रसन्ति। स्थितिनाट्ये तत्र अस्मिन् क्रमस्तोत्रे लिखितम्। अनुत्तर विश्रांति भूमे अत्र भावात्मके जगति करवीरनामनि एतदाख्ये भूतानां। ये भावात्मके जगति अत्र भावरूप जगति तत्र जगत् ये भावरूपः वर्तते सद्भूतः। तत्र एतदाख्ये भूतानां घस्मरे करवीरः। करवीरनाम श्मशाने। करवीरनामकश्मशान विषये तृतीय विमर्शस्य द्व्यशीतितम पदे अवलोकनीयं। तं श्रुतं प्रसिद्धं महाकालमपि ग्राहकं प्रमातारं प्राणग्रहीतारं वा असव एव हुताशने अग्निः। अग्नौ अग्नि तत्र कालाग्निरुद्रे यद्वा विमर्श मह्नौ भर्गशिखायां दुःखेन ग्रहीतुम् अशक्याः। दुःखेन हुताशो अग्निः केनापि ग्रसितुं न शक्यते। अग्निर्यथैको भुवनं प्रविश्य रूपं प्रतिरूपो वरिष्ठ। तो तस्य अग्नेः महत् कष्टं केनापि अग्निः आत्मसात् न क्रियते। दुःखेन ग्रहीतुम् अशक्यम् अपि अग्निं त्वं ग्रससि। प्राणाग्निना अपि अशक्तिप्रतिरोधा शक्तिर्महाकालम् अपि प्राणिभक्षक श्मशानाधिपं ग्रसति।
अत्र महाभूतपक्षे इह भूतघस्मरे तत्र नक्तं महाभूतलये श्मशाने नक्तं यत्र ज्ञान ये योग निद्रा यत्र भवति काला तस्मिन् निद्रायां प्रलय काले महाभूतलये श्मशाने महाभूतानां यत्र लयः भवति तस्य नाम भवति श्मशान। और अष्टमहाभूत पक्षे अष्टधा प्रकृति पक्षे अष्ट श्मशानानि भवन्ति। ये स्वच्छन्द तंत्र रीत्या तत्र उज्जयिनी करवीरः किं वर्तते द्वितीयः उज्जयिनी करवीरः काशी एवं अष्ट श्मशानानि भवन्ति। तो तत्र अष्टमहाभूतानां संहारे कृते सति स्वयं तत्र निवसति अत इत्येव श्मशानवासः। अथ इदानीं दिक्चक्री दिक्खेचर्योः संहारक्रमं वर्णयन् मातृवैभव प्रकर्षं दर्शयति। दिक्चरी दशसु दिक्षु यावहि दिक्चरी दश दिक्षु यावहि तत्तदिन्द्रियमयीषु जृम्भते तत्तदिन्द्रियमयीषु जृम्भते अन्तरं वकरणत्रये च या अन्तरम्बकरणे त्रये च या विचरी कलसिते च त्वत्प्रिये खेचरी गलसिते च तत्प्रिये त्वष्टुरम्ब शिवबोधभास्वतः त्वष्टुरम्ब शिवबोधभास्वतः सृष्टितः प्रभृतिया मरीचयः सृष्टितः प्रभृतिया मरीचयः द्वादशक्रमपदत्रयोर्ध्वगा द्वादशक्रमपदत्रयोर्ध्वगा असुसञ्चरसि वा त्रयोदशी स्थासु सञ्चरसि वा त्रयोदशी सक्रमाक्रमविमिश्रभावतः सक्रमाक्रमविमिश्रभावता तत्क्रमस्त्रितयचारुवीक्षणः त्वत्क्रमस्त्रितयचारुवीक्षणः तुर्यरश्मिगुणविक्रमैकभूः तुर्यरश्मिगुणविक्रमैकभू त्वं क्रमत्रिगुणभीमकाल्यसि त्वं क्रमत्रिगुणभीमकाल्यसि सक्रमाक्रम अस्य ये एतेषाम् अन्योन्य सम्बन्धः प्रतीयते। अतएव अस्माभिः त्रयाणां सहैव पाठः कृतः। दिक्चरी खेचर्योः संहारक्रमं वर्णयन् मात्रवैभवं प्रकर्षयति। दिक्चरी दिक्षु दशसु दिक्षु या बहिः तत्तदिन्द्रियमयीषु जृम्भते। अत्र दिक्चरी इत्यनेन किंचित अत्र दश इंद्रियाणाम इंद्रिय रूपेण तेषां ग्राह्य रूपेण दश दिक्षु या चलति सा भवति दिक्चरी। तत्तदिन्द्रियमयीषु जृम्भते श्रोतत्वचक्षुजिह्वा घ्राण वाक् पाणिपादोपस्थपायो एवं दशेन्द्रियाणां तत्र भूत सूक्ष्म इंद्रियाणां रूपेण दश दिक्षु या संचरति सा भवति या चित् शक्तिः संचरति सा भवति दिक्चरी। और अंतरम्बकरणत्रये च या दश दिक्षु चरति सा दिक्चरी। और मन बुद्धि अहंकार इति रूपेण मन बुद्धि अहंकार रूपेण कर्णत्रये या अंतर्मुखतया या संचरति सा भवति खेचरी। खेचरी गलसिते च त्वत्प्रिये। खेचरी दिक्चरी स्वस्व विषयान् आदाय ते सर्वे त्वत्प्रिये अर्थात त्वत्प्रिये परमशिवे तत्सर्वं प्रविलीयते। खेचर्यादि शक्ति चतुष्टयाधीश्वरी बहिदृश्य प्रपंचे तत्तत्इन्द्रियमयीषु दशसु दिक्षु पूर्वोत्तर पद पश्चिम दक्षिणाख्यासु सान्तरालाः कालासु अधः और ऊर्ध्वादिक्रम संकलन योग संख्यासु प्राच्यादि व्यवहार कारणभूतासु दिक्षु। प्राची वदे इंद्री आग्नेयी यामी नैऋदी वरुणी वारुणी वायु सौम्या और ईशान्य अष्टौ दिक्षु विदिक्षु भवति अष्टौ और उपरि भवति नवमः अधस्तात् भवति दशमः। तो एवं दश इंद्रियाणां दश दिक्षु या व्याप्तिर्भवति अर्थात संचारः भवति सा शक्तिः जृम्भते बहिर्मुखतया स्थूले और सूक्ष्मे अंतःकरणत्रये च बुद्ध्यहंकार मनस्सु या खेचरी जृम्भते। खेचरी दिक्चरी इत्यनयोः
भेदः अत्र अस्य भवते ये प्राकरणिकः वर्तते, यस्य प्रकरणं तस्य तादृशम् एव परिभाषितम्। खेचरी गोचरी दिग्चरी भूचरी आदिशक्तीनां मतभेदेन वर्णनं पूर्वमेव स्तरेण कृतं विद्यते। तन्त्रालोके किञ्चित् भेदः वर्तते। चिदगनचन्द्रिकायाः प्राक्तने श्लोके भिन्नं वर्तते। तत्र खेचरी येषां पृथिवी अप तेज वायु आकाश इत्यादि संपर्क शब्दस्पर्शरूपरसगन्धादि संयोगेन भरमुखतया तत्र प्रवर्तकत्वम् उपरि श्लोकेषु विचारितं प्रतिपादितं। तो एषु एव प्रतिविज्ञा यद्वा आगमिकानामपि बहुविधाः सम्प्रदायाः भवन्ति, तत्रापि स्वस्वमतानुसारेणैव एतासां सर्वेषां व्याख्या क्रियते। तत एव पर्यनुयोगः साम्येद इत्यत्र न संशीति। अभ्यन्तरचारिणा स्वशक्तयोः कालकाल्याः नावशेषिताः चेत् अन्येषां का कथा। बाह्यचारिण्याः दिक्चर्याः अभ्यन्तरचारिण्याः खेचर्याः तापि नावशिष्यन्ते। तो अन्येषां येषां प्रसरपरम्परायां यत् किमपि आपतति तेषां विषये तु किं वक्तव्यं। क्रमः कालकृत एव। कालक्रमः, कालः नाम क्रम एव। कालः ये अत्र भर्तृहरिणापि अपि लिखितं। क्रमः तत्र आनुपूर्वी रामसरायजी गता किं निर्गता। क्रमः नाम कालक्रमः। कालस्य भवति कालो अस्ति। जी जी कालो अजरस्व दीर्घ प्लुत संज्ञा स्यात्। जी जी ऊष्य वामिव कालो अस्येति उकालो। जी कालः कालः क्रमम् अनुसरति। कालक्रमः यः अपि जी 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 शब्दशास्त्रेपि क्रम एव काल वर्णानाम् उच्चारणं जी संपदा तस्यैव नाम कालकृत एव क्रमः। जी जी अत्र परिभाषा दत्ता संपदा मूर्तीनाम् उपचयापचया संलक्ष्यन्ते स कालः स यद्यपि एकः तथापि आदित्यगति सम्मिश्रणात् क्षणलवनेशा निमेषा परार्धात् पर्यन्तं एक एव कालः वस्तुतः एक एव भवति। जी जी संपदा आदित्यगत लवादि सावयवत्वेन जी जी प्रतिभासमात्रं संपदा सावयवत्वं प्रतिभासमात्रम्। अच्छा, आदित्यगति सम्मिश्रणात् क्षण विपरिणामी इति संज्ञार्थकृता समाहारे। कालस्य तत्र कालः क्रमः कालः क्रमं कलयति। स च कालः प्रतिक्षण विपरिणामी। न केवलं मूर्तीनाम् एव उपचयापचय हेतुः नहीं, मूर्तिषु असत्सु अपि कालस्य नित्य किं भवति प्रतिक्षण विपरिणामित्वं वर्तते। ये आगमिकानां सिद्धान्तः, बौद्धानाम् एवमेव सिद्धान्तः। क्षणस्य क्षणिकत्वस्य धारावाहिकता बौद्धैरपि स्वीक्रियते। कालेन मूर्तिषु सत्सु अपि मूर्तीनाम् उपचय अपचय हेतुत्वं तत्र तु हेतुमात्रं वर्तते, किन्तु स्वतः अपि कालस्य प्रतिक्षण विपरिणामित्वं आगमिकाः बौद्धादयः अपि स्वीकुर्वन्ति। संहारार्थकतां समाहरति। संहारदर्शने संहारस्यैव विजयोद्घोषो ग्रन्थे महता समारोहेण वर्णितो जृम्भते। तत्र संहारस्य एव यतोहि तत्र संहारमुखेनैव अस्य अध्यायाः क्रमः प्रवर्तते। अत एव संजिहीर्षा यदि तत्र एक एव अस्य कश्चित् भेदः नास्ति। केवलं एक राम कहे सुख होता है, कृष्ण कहे दुख जाए। सुख निवृत्ति सुख प्राप्ति दुख निवृत्ति इत्यनयोर्नास्ति भेदः। एवमेव संहार इति संहार मुखेन यदि ये क्रियते, संहार मुखेन यदि अत्र उपास्यते तो तत्र भवति दुख निवृत्ति मुखेन भवति संहार, परमानंद प्राप्ति मुखेन भवति सृष्टिः।
तो एवं सृष्टिक्रम सृष्टि संहार इति त्रयोः अपि येषु सत्सु असत्सु अपि स्वातन्त्र्येण क्रमत्रयातीता भगवती वर्तते। सा काली अपरपर्याय संवित स्वभावा विमर्श शक्तिरेव। तो यदि तस्य एकस्तु भवति काल व्यापिनी वस्तुषु मूर्तिषु व्यापिनी व्याप्य तेषां उपचयापचय हेतुभूता संवित शक्तिः। द्वितीया शक्तिः वर्तते या सदैव संविदेशा स्वयं प्रभा। नोदेति नास्तमायाति संविदेश स्वयं प्रभा। तत्र सा संविद स्वभावा विमर्शतिरेव तस्याः स्तुतिं मा रचयन् ग्रन्थकारः महाकविः मातरं स्तौति। त्वष्टुरम्ब शिवबोधभास्वतः त्वष्टुरम्ब शिवबोधभास्वतः सृष्टितः प्रभृतिया मरीचयः सृष्टितः प्रभृतिया मरीचयः द्वादशक्रमपदत्रयोर्ध्वगा द्वादशक्रमपदत्रयोर्ध्वगा तासु सञ्चरति वा त्रयोदशी। तासु सञ्चरसि वा त्रयोदशी। एकः अपरः आगमिकः क्रमः भवति। तततीव ये निष्णाताः आगमशास्त्रे ये पारंगताः सन्ति तेषामेव बोधगम्यः विषयः। तत्र सर्वादौ संहारः भवति, तदनन्तरं भवति सृष्टिः, तदनन्तरं भवति स्थितिः। प्राक्तनेषु श्लोकेषु संहारमुखेन भगवत्याः स्तवनं विधाय इदानीं सृष्टिमुखेन तस्याः स्तवनं क्रियते। त्वष्टा नाम सूर्यः शिवबोधस्वभावतः स्वप्रकाशात्म अन्तः सूचित सूर्यः शिवबोधभास्वतः शिवबोध स्वप्रकाशात्मनः शिवस्य भास्वतः शिवस्य सृष्टितः प्रवृत्ति तस्य चित् सूर्यस्य या नादात्मनः चित् सूर्यस्य या मरीचयः रश्मयः ता सृष्टितः प्रभृति भासन्ते। भास्वतः सूर्यस्य सृष्टितः प्रभृति या रश्मयः प्रसृताः। ये सृष्टिक्रमः भवति तत्र तु 37 तत्त्वात्मकं प्रपञ्चरीत्या शिवादि धरण्यन्तं प्रपञ्चं यद्वा पंचकलात्मकं प्रपञ्चं 20,200 भुवनात्मकं प्रपञ्चं तादृशं प्रपञ्चं देव्याः रश्मिभिः चित् सूर्यस्य चित् तत्र परमार्ककाली तत्र परमार्कस्य अपि देव्याः रूपत्वं मन्यते। परमार्कः भवति चित् सूर्यः। पुरा मार्तण्ड इत्यस्य व्युत्पत्तिः आगमिकी व्युत्पत्तिः एवं वर्तते। येन विना यः मृतं मण्डं स्यात् ययाधिष्ठितः मार्तण्डम् अर्थात चैतन्यं जगज्जन्मादि हेतुः भवति। तस्य नाम मार्तण्ड। सृष्टितः प्रवृत्तिया मरीचयः 12 क्रमपदत्रयोर्ध्वगा। 12 क्रमः मार्तण्डस्य तत्र षण्ठवर्ज्यमातृकां षण्ठवर्ज्यं 12 स्वरात्मकं भवति। 12 क्रमः पदत्रयोर्ध्वगा। तत्र पदत्रयोर्ध्वगा 12 पदत्रयं यदानीं पदत्र सृष्टि त्वष्टा मरीचयः संहारं यावत् जगति प्रसृता कृत्यजातं निर्वहन्ति तदनन्तरं 12 प्रकारक क्रमपदे स्थिता। ये सृष्टि स्थिति संहाराः त्रयस्तेभ्योऽपि ऊर्ध्वं गता कार्यजातं निभालयन्ति। 12 क्रमः भवति। ये 12 यथा पिंडांडे 12 रश्मयः अनाहत चक्रस्य 12 दलेषु अकारादि और अहकारांत षण्ठवर्ज्य स्वराः भवन्ति। एवमेव बहिः यद्वा पृथ्वी यद्वा श्रोत्रचक्षुजिह्वा रसना घ्राण वाक् पाणिपाद मन बुद्धि आहत्य 12 कर्णेन्द्रियाणि भवन्ति। एवमेव पिंडांडे ब्रह्मांडे 12 राशयः भवन्ति। कथं जी बाबू जी? जी स्वामी 12 राशयः भवन्ति। एवमेव पिण्डाण्डेपि 12 कर्णानि भवन्ति। यद्वा 12 अक्षराणि स्वराणि भवन्ति। सृष्टिसंहारत्रया तेभ्योऽपि ऊर्ध्वं गताः सर्वं कार्यजातं निभालयन्ति व्याप्नुवन्ति। तासु समष्टिरूपतया 12 अपि ऊर्ध्वं 13 रूपेण स्थिता।
तो त्रयोदशी रूपेण एक ये त्रयोदशी यथा भवति द्वादश संक्रांतयः भवन्ति और त्रयोदशी भवति किं भवति अधिकमासः पुरुषोत्तम मासः एवं द्वादशेभ्योऽपि ऊर्ध्वं त्रयोदशी रूपेण स्थिता त्वं सर्वं व्याप्नुवति अर्थात द्वादशान् द्वादश सूर्यान् तत्तत् कर्णमण्डलं यद्वा तत्तत् राशिमण्डलान् व्याप्नुवति अपि तत ऊर्ध्वं नियामिकात्वेन सञ्चरसि अहं रुद्रेभिर्वसुभिश्चरामि अहम् आदित्यैरुत विश्वदेवैः आदित्यैः लिखितम् अहं रुद्रेभिर्वसुभिश्चरामि अष्टवसुः एकादश रुद्र अहम् आदित्यैः द्वादश आदित्यैः चरामि तत्र चरामि इत्यस्य परस्मैपदे छन्दसि छान्दस प्रयोगात् चालयामि इत्यपि अर्थः ऊहितुं शक्यते एतान् स्वस्वव्यापारे नियोजयामि प्रेरयामि द्वादशानां समष्टिरेव त्रयोदशोदशी त्वं न तु अन्यत् किमपि पदं कालं भेदानां आनन्त्यं भवेत् तो कामं भेदानाम् आनन्त्यं भवेत् तत् समष्टेस्तु पार्थक्यम् अनुत्तरत्वं च स्यादेव तत्र येषां भेदानाम् आनन्त्यं त्रयोदशीत्वम् एव त्रयोदश्या यथा राशीनाम् एकैकस्मिन् भावे ये कति भवन्ति अंशाः कति भवन्ति षष्टि भवन्ति 30 वा सूक्ष्मगणिते पाश्चात्यानां गणिते एकस्मिन् एव राश्यां ये कति अंशाः भवन्ति 30 अंशाः जी 30 अंशाः 30 अंशाः भवन्ति एवमेव 30 अंशानामपि अवान्तरभेद एकैकस्य अंशस्य बहुविधा भेदाः भवन्ति जी षष्ठी कला भी वर्तते षष्टि एकस्मिन् अंशे षष्टिकला भवन्ति जी एकस्मिन् कलायां कति त्रुटयः सन्ति एकस्मिन् कलायां षष्ठी विकला भवति षष्टि विकलाः भवन्ति एकस्मिन् त्रुटयः कति भवन्ति एकस्मिन् विकलायां तत्र भेदानाम् आनन्त्यं भवति न वा कामं भेदानाम् आनन्त्यं भवेत् तत् समष्टेस्तु पार्थक्यम् अनुत्तरत्वं च स्यादेव किन्तु आनन्त्ये सति अपि प्रसरदशायां मरीचीनां वरं बहु भेदानाम् आनन्त्यं किं न स्यात् किन्तु एभ्यः अतीता या भगवती वर्तते तत् समष्ट्येः पार्थक्यम् अनुत्तरम् एव भवति एभ्यः अतीतः अनुत्तरः एक एव भवति तत्र सद्वितीयत्वम् अपि न भवति अथ इदानीं तुरीयशक्तेः अनाख्यायाः सृष्टिः व्याख्याता स्थितिर्व्याख्याता संहारः व्याख्याता यद्यपि व्युत्क्रमेण तथागमिकानां परंपरा वर्तते आदौ संहारः तदनन्तरं सृष्टिः तदनन्तरं स्थितिः तो एवं क्रमं व्याख्याय इदानीं क्रमोत्तीर्णां भगवतीं स्तौति अथ इदानीं तुरीयशक्तेरनाख्यायाः विक्रमत्वात् तुरीयशक्तिः जागृत भवति सृष्टिः स्थितिः स्वप्नं भवति स्थितिः और सुषुप्तिर्भवति संहारः तुरीयः भवति अनाख्यः तुरीयातीतः भवति भासाक्रमः तो तस्य निदानं तस्याः संवित्त्वमेव इति तथ्यं विनेयजनबोधनो बोधोपयोगाय व्याहरन् मातुर्भीमकालीत्याख्यां प्रस्तौति भीमकाली यद्यपि अत्र तु भीमकाली महाभारती भीमेन उपास्यत्वात् भीमकाली भीमाकाली इति वा नाम भवति किन्तु तत्र अस्य अर्थः भीमकाली इति पदं क्रमस्तोत्रात् प्राप्यते क्रमस्तोत्रे भीमकाली इति पदं ततः आगच्छति सक्रमा क्रम विमिश्र भावतस्त्वत्क्रमत्रितयचारुवीक्षण सक्रमा क्रम विमिश्र भावतस्त्वत्क्रमत्रितयचारुवीक्षणः तुरीयरश्मिगुण विक्रमैकभूभू त्वं क्रमत्रिगुणभीमकाल्यसि तुर्यरश्मिगुण विक्रमैकभूस्त्वं क्रमत्रिगुणभीमकाल्यसि एकः क्रमः भवति द्वितीयः अक्रमः भवति तृतीयः क्रमाक्रमयोर्मिश्रणं भवति क्रमरूपा अक्रमरूपा और क्रमाक्रमयोः मिश्रभावः भवति त्वत्क्रमस्त्रितयचारुवीक्षणः
भगवत्या सृष्टिक्रम स्थितिक्रम संहारक्रम और व्युत्क्रम। क्वचित् संहार पूर्वं सृष्टि स्थिति क्रमः, क्वचित् संहार सृष्टि स्थिति क्रमः। अस्य कृते ये संपूर्णं क्रमस्तोत्रम् अस्माकं श्रीविद्यान्तरभूत कालकर्षिण्याः एकः मन्त्रः वर्तते। ये भवता स्मर्यते रामसलाई संसृष्टि नित्ये नमः, हम स्थिति पूर्णे नमः। प्रशस्त पुरुषाकृतिः भवतु काल संकर्षिणी। सा एव काल संकर्षिणी भगवती। अस्माकं मते अस्याः अल्पायु दोष निवारणाय दीर्घायुत्वाय अस्य उपासना क्रियते। तत्र संसृष्टि हंस्थिति रं महासंहारिणी रंग हस्तप्रेम महानाख्या। तदनन्तरम् अस्मिन् महा अनाख्याक्रमः तुरीयशक्ति अनाख्याक्रमः अनाख्याक्रमः अत्र आराध्यते। तत्र क्रमः अपि भवति अक्रमः अपि भवति, क्रमाक्रमयोर्विमिश्रणम् अपि भवति। तु ये क्रमत्रितय त्रिप्रकारः यत् क्रमः तत्र त्वत्क्रम इति पदेन, नो चेत् यदि केवलम् अक्रमस्यापि क्रमत्वम् एव प्रसज्येत। एवं त्वत्क्रमः त्रितयचारु वीक्षणः तुरीयरश्मि गुणविक्रमैकबहुः। तुरीयक्रमः भवति तुरीयरश्मि गुणविक्रमैक। विक्रमः अत्र विपूर्वकम् अपि गत्यर्थं भवति, अन्यत् किमपि वा। विक्रमैक क्रमोपाद विक्षेपे विशेषतया तव यः क्रमः अक्रमः क्रमाक्रमयोः विश्रम यत् मिश्रणं यत् दृश्यते तत्र तुरीयरश्मि गुणविक्रमैकभो तुरीयः भविष्यति एभ्यः परतरः। न तु क्रमः न तु अक्रमः न तु क्रमाक्रमयोर्विश्रमः। तो एक क्रमैक भूः त्वत्क्रम त्रिगुण भीमकाल्यसि। तव क्रमः ये त्रिगुणात्मकं यत् तव क्रमः त्रिगुण विपेक्षया तर्हि एव तव भीमकाल्यसि। भीमाः ओम तत्सद्गुरुब्रह्मणे नमः। भीम नाम भीषयति इति भीमः। क्रमत्रयाणां यच्चक्रं घोरघोरतरं महत् कालरूपं मरीच्याद्यं त्वाष्टं कल्पान्तकान्तकम् आचरेत्तुमहाचारचातुर्येणैव तत्र च या कला घोरघोराग्रा तस्याः सा तुर्यगा शिवा। षष्ठे आनिके ये विवेके नाम कश्चित् अस्य विवेक नाम टीका वर्तते। तस्मिन्नेवं लिखितम्। एकाली करणस्वभावभावे तत्क्रमः अनाख्याख्यः त्रितयेन सृष्ट्यादिना चारुशोभनं वीक्षणं साक्षात्कारो यस्य सः कथं भूतौ क्रमः सक्रमः। क्रमाक्रमाभ्यां सह विमिश्रो भावः यत्र तथा तर्हि एव त्वत्क्रम इति लिखितं। नो चेत् अक्रमः क्रमराहित्यम् एव स्यात्। अनाख्यक्रमे क्रमाक्रमयो विमर्शभावे अवतिष्ठति। कीदृक् तदनाख्यक्रमः तुर्यरश्मिर्गुणाः सृष्ट्यादित्रयः तेषां क्रमराहित्यं विक्रमत्वं तथैव। यथा लोके विप्रसिद्धं कदा जनाः स्वपिति स्वप्नानन्तरं जाग्रदवस्था इव स्यात् नास्ति नियमः। स्वप्रसुप्तः सन् तदनन्तरं स्वप्नम् अवलोकयति। स्वप्नम् अवलोकयन् कदाचित् सुषुप्त्यवस्थायां तस्य वित्थानं जाग्रदवस्थायां वित्थानं भवति। स्वप्नम् अवलोक्य कदाचित् गाढं प्रसुप्तः भवति। तो एवं नियमः नास्ति यत् सुषुप्तेरनन्तरं जाग्रदेव स्यात्, जाग्रदवस्थायानन्तरं स्वप्नम् एव स्यात्, स्वप्नावस्थायानन्तरं सुषुप्तिरेव स्यात् इति क्रमः। साधारणतया तु जाग्रत् स्वप्न सुषुप्तिः और व्युत्थाने सुषुप्तिः स्वप्न जागृति क्रमः वर्तते। तो एतेषां त्रितयानां क्रमः अक्रमः इति तयोः क्रमाक्रमयोर्विमर्शनात् विमर्शनेभ्यः विलक्षणात् चतुर्थः कश्चित् भवति तुरीयक्रमः। तस्य तादृशीं भगवतीं तुरीय अनाख्यचक्रे क्रमस्य अभावात् तादृशक्रमराहित्यस्य एकमात्रं भूस्थानं त्वमेवासि। स्पष्टं जायते भवि भट्ट जी? नहीं जी हाँ विचार। क्रमाणां गुणत्रयेण या आख्या तव इत्याह भीमकाली।
क्रमाणां त्रिगुणैस्तु त्वं भीमकालीयसि द्वादश त्रयोदश वा मुख्यभेदाः कालीशक्तिर्विवेके प्रोक्ता। विवेक नाम काचित् टीका कस्यचित् ग्रन्थस्य टीका वर्तते। तत्र भीमकाल्याः परिगणनं नास्ति तथापि इह वर्णना। तत्र भीमकाली इत्यस्य उल्लेखः नास्ति, अत्र तु भीमकाली। चिदगगनचन्द्रिका ग्रन्थस्य वैशिष्ट्यं द्योत्यते। केषाञ्चित् मते केनचित् विदुषा क्रमस्तोत्रस्य पञ्जिका मात्रं वै। पञ्जिका भवति यथा कुञ्जिका भवति, किञ्चित् विवरणं ततोपि अधिकं भवति, तादृशी पञ्जिका भवति। तो पञ्जिकायाम् एवं न शक्यते यत् पञ्जिकायां स्यात् और मूले ग्रन्थे तन्न स्यात्। तो एवं चिदगगनचन्द्रिका ग्रन्थस्य तत्कर्तुश्च वैशिष्ट्यम् अत्र द्योत्यते। परापरादिभेदेन तुरीया शक्तिः कालकर्षिणी, सापि परमभूमिस्थिता हठात् कृत्स्नं क्रमम् अधिष्ठाय समुजृम्भते यथोक्तं विवेके। श्रीमत्सदाशिवपदेऽपि महोग्रकाली भीमोत्कटभ्रुकुटिरेष्यति भङ्गभूमिः इत्याकलय्य परमां स्थितिमेत्य काल संकर्षिणीं भगवतीं हठतोऽधितिष्ठेत्। एवं परमां स्थितिं आकलय। परमां स्थिति सदाशिवपदे महाउग्रकाली भीम उत्कटभ्रुकुटिः एष्यति भङ्गभूमि। सदाशिवपदे किं भवति? सचराचरं प्रविलीयते। तो तस्य प्रविलापनाय कश्चित् आर्भटी विशेषा आसाद्यते। सा आर्भटी युता संवित शक्तिः भवति भीमोत्कटभृगुटिरेशवं महोग्रकाली इत्याकलय्य परमां स्थितिमेत्य कालकर्षणी भगवती हठतोऽधितिष्ठे। ज्ञानगर्भ ज्ञानकलिकायां क्रमत्रया समाश्रय व्यतिरेकेण या संततं क्रमत्रयलङ्घनं विदधति त्रिविभात्युच्चकैः क्रमैक वपुरक्रम प्रकृतिरेव या शोभते करोमि हृदि तामहं भगवती परां संवित्। क्रमः सृष्टिसंहाराणाम् आभास विच्छेद स्वभावः, अक्रमः युगपत्तेषाम् अवभासः। तौ क्रमाक्रमावाक्रमातीति क्रमाक्रमाक्रमिणी सृष्टादि क्रमत्रय रूपम् अवभासयन्ति वि तदवरति तत्त्वेन वर्धनेन परिस्फुरति क्रमाक्रम वपुः क्रमाक्रम कलेवरा अनाख्या परमेश्वरी समित परामृष्टा भवति इति परापरादिक्रमः कालकर्षिणी क्रमस्य गुणैः सा भीमकाली इति नामधेया भवति। अनाख्य शक्ति सकाशादेव द्वादश मरीचय उदयं यान्ति। या सा च अनाख्याचिदाकाश संश्रिता प्रकाश अभिन्नत्वेन साकं समरसा तिष्ठति इति तंत्रागम गूढ़रहस्यं साधकान् उपदिश्य प्रस्तौति। प्रकाशा भिन्न शिवेन साकं सामरस्येन अनाख्या भगवती चिदाकाश संश्रिता भवति। तुरीयातीत दशायां सा परमेश्वरेण अविनाभावभूता तिष्ठति। इदानीं भगवत्याः मूल किम् अत्र दशकराः ये यस्मिन् किं वर्तते प्रथमचरित्रस्य दिव्याः किं वर्तते ध्यानं नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ सुवति हरौ कमलजो हन्तुं मधुं केतु। अस्य प्रथमं किमस्ति? खड्गं चक्रगदे खड्गं चक्रगदेषु चापरिधान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां द्वितीयमास्य पाददशकां सेवे महाकालिकां यामत् अस्त्वौत सुपिते हरौ कमलजौ हन्तुं मधुं। अस्याः एव दशभुजायाः आद्यायाः अत्र निदान रहस्यपूर्वकम् आध्यात्मिक रहस्यपूर्वकं भगवत्याः स्तवनं क्रियते। यत्र कालिदशते कराः स्थिता द्वेचयान्त्युदयमप्यमूर्ध्वतः मूर्यतः
तन्नभः श्रेयसि सर्वतः परम् तन्नभः श्रेयसि सर्वतः परम् त्वं प्रकाश शिवचंद्रिका सती। त्वं प्रकाश शिवचंद्रिका सती। हे भगवती, अत्र किं लिखिते हे हे काली, ये यत्र ते दशकराः स्थिताः द्वे च यान्ति अमूर्यतः अर्थात 12 तन्नभः श्रेयसि सर्वतः परम तत्र नभः श्रेयसि चिदाकाशं व्याप्नोति। तो चिदाकाशे कया रीत्या स्थिता स्वप्रकाश स्वप्रकाश शिवचंद्रिका सती। प्रकाश रूप शिवस्य स्वप्रकाश तत्र त्वं प्रकाश शिवचंद्रिका सती यद्वा स्वप्रकाश शिव स्वप्रकाशात्मनः शिवस्य चंद्रिका सती। अर्थात शिवः अत्र चंद्र रूपेण, यतोहि चिदगगन चंद्रिका रूपी भगवती। चंद्रिका वस्तुतः चंद्रमसः छटा भवति, तस्य प्रकाशः भवति चंद्रः चंद्रिका और चंद्रः भवति प्रकाशकः। तो एवं प्रकाश शिव तस्य चंद्रिकायाः सति त्वं तस्य चिन्नभसि सर्वतः परम मेभ्यः दशकराः येभ्यो उपरि यतः दशदिक्षु व्यापकं यद्भवत्याः स्वरूपं भगवत्याः स्वरूपं वर्तते तं नभं समाश्रित्य सर्वतः सर्वं व्याप्नोति और चिदाकाशे त्वं शिवस्य शिवरूप चंद्रमसः चंद्रिका रूपेण विराजमानः। तो तस्यैव चिदाकाशस्य अभिन्नमम्बरं चिदाकाशस्य अत्र भविष्यति। श्वः अस्य विचारः श्वः भविष्यति। ओम नमोऽहं प्रकाश ओम नमोऽहं पदार्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम शिवाय सततं पंचकृत्य विधायिने चिदानंद परमार्थाय। प्रणम्यन्ते स्वामी जी। प्रणम्यन्ते स्वामी। नमो नारायण। नमो नारायण स्वामी। श्री गुरुभ्यो नमः।